षट्त्रिंशत् सर्गः सर्गं 36 अङ्गुलीयकप्रदानम्। भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रश्रितं वाक्यं सीता प्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः रामनामाङ्कितं चेदं पश्य देव्यङ्गुलीयकम्। प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना समाश्वसि हि भद्रं ते क्षीणदुःखफलाह्यसि। गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषणं भर्तारमिव सम्प्राप्ता जानकी मुदिताभवत्। चारु तद्वदनं तस्याः ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट्। ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशशंस महाकपिं। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम येनदं राक्षसपदं त्वयैकेन प्रदर्शितं। शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता घोष्पदीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभ यस्य ते नास्ति सन्त्रासो रावणानापि सम्भ्रमः। अर्हसे च कपिश्रेष्ठ मया समभिभाषितुं यद्यपि प्रेषितस्तेन रामेण विदितात्मना। प्रेषयिष्यामि दुर्धर्षो रामो न ह्यपरीक्षितं पराक्रमवविज्ञाय मत्सकाशं विशेषतः। दिष्ट्या सकुशली रामो धर्मात्मा सत्यसङ्गरः लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। कुशली यदि काकुत्स्थः किन्नु सागरमेखलां महीन्दहति कोपेन युगान्ताग्निरिवोत्थितः। अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे ममैव तु न दुःखानाम् अस्ति मन्ये विपर्ययः। कच्चिन्न व्यतितो रामः कच्चिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः। कच्चिन्न दीनः सम्भ्रान्तः कार्येषु च न मुह्यति कच्चित् पुरुषकार्याणि कुरुते नृपते सुतः। द्विविधं त्रिविधोपायम् उपायमपि सेवते विजिगीषु सुहृत् कश्चित् मित्रेषु च परन्तपः। कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः। कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः कच्चित् पुरुषकारञ्च दैवञ्च प्रतिपद्यते। कच्चिन्न विगतस्नेहः विवासान्मयि राघवः कच्चिन्मां व्यसनादस्मान् मोक्षयिष्यति वानर। सुखानामुचितो नित्यम् असुखानामनूचितः दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति। कौसल्यायास्तथा कश्चित् सुमित्रायास्तथैव च अभीक्ष्णं श्रूयते कच्चित् कुशलं भरतस्य च। मन्निमित्तेन मानार्हः कच्चिच्छोकेन राघवः कच्चिन्नान्यमना रामः कच्चिन्मां तारयिष्यति। कच्चिदक्षौहिणीं भीमां भरतो भ्रातृवत्सलः ध्वजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते। वानराधिपति श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैः वृतोदन्तनखायुधैः। कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्छरजालेन राक्षसान् विधमिष्यति। रौद्रेण कच्चिदस्त्रेण ज्वलता निहतं रणे द्रक्ष्याम्यल्पेन कालेन रावणं ससुहृज्जनम्। कच्चिन्न तद्धेम समानवर्णं तस्याननं पद्मसमानगन्धी मया विना शुष्यति शोकदीनं जलक्षये पद्मविवातपेन। धर्मापदेशात् त्यजतश्च राज्यं
मां चाप्यरण्यं नयतः पदातिं नासीद्यथा यस्य न भीर्न शोकः कच्चित् सधैर्यं हृदये करोति न चास्य माता न पिता च नान्यः स्नेहाद् विशिष्टोऽस्ति मया समो वा तावत्वहं दूतजजीविषेयं यावत् प्रवृत्तिं शृणुयां प्रियस्य इतीव देवी वचनं महार्तं तं वानरेन्द्रं मधुरार्थमुक्त्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम रामा सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमादाय वाक्यमुत्तरमब्रवीत् न त्वामिहस्तां जानीते रामः कमललोचने तेन त्वां नानयत्याशु शचीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हर्युरुक्षगणसङ्कुलाम् विष्टम्भयित्वा बाणौघैरक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थशान्तराक्षसाम् तत्र यद्यन्तरा मृत्युः यदि देवाः सहासुराः स्थास्यन्ति पथि रामस्य सतानपि वधिष्यति तवादर्शनजेनार्ये शोकेन स परिप्लुतः न शर्म लभते रामः सिंहार्दित इव द्विपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दर्दुरेण च ते देवी शपे मूलफलेन च यथा सुनयनं वल्गु बिम्बोष्ठं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रश्रवणे गिरौ शतक्रतुमिवासीनं नाकपृष्ठस्य मूर्धनि न मांसं राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमम् नैव दंशान्न मशकान् न कीटान्न सरीसृपान् राघवोपनयेद्गात्रात् त्वद्गतेनान्तरात्मना नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशङ्गतः अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा फलं वा पुष्पं वा यद्वान्यत्सु मनोहरं बहुशोः प्रियेत्येवं श्वसंस्थामभिभाषते स देवि नित्यं परितप्यमानः त्वामेव सीतेत्यभिभाषमाणः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखे साम्बुदशेषचन्द्रा निषेव वैदेहसुता बभूव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 37 सर्गः।